श्रीगुरुभ्यो नमः। तद्गुणसारत्वात्तु तद्व्यपदेशः प्राज्ञवत्। सिद्धान्तसूत्रम् एवं प्राप्ते ब्रूमः तद्गुणसारत्वात्तु। अत्र तुशब्दः वर्तते। अनेन ज्ञायते इतः आरभ्य सिद्धान्तः इति। पूर्वपक्षनिराकरणार्थः तुशब्दः। तुशब्दः पक्षं व्यावर्तयति। नैतदस्ति अनुरात्मा इति। उत्पत्त्यश्रवणाद्धि परस्यैव तु ब्रह्मणः प्रवेशश्रवणात् तादात्म्योपदेशाच्च परमेव ब्रह्म जीवः इत्युक्तम्। जीवस्य उत्पत्तिर्न श्रूयते, किन्तु अविकृतस्यैव ब्रह्मणः शरीरानुप्रवेशः इति श्रूयते। जीव ऐक्यञ्च उपदिश्यते। एतदन्यथानुपपत्या परमेव ब्रह्म चेत् ब्रह्म जीवः। तस्मात् यावत् परं ब्रह्म तावानेव जीवो भवितुमर्हति। परं ब्रह्म यावद्वर्तते तावदेव जीवोऽपि भवितुमर्हति। यत्परिमाणकमस्ति परिमाणक एव जीवोऽपि भवितुमर्हति। परस्य च ब्रह्मणः विभुत्वमाम्नातं तस्मात् विभुर्जीवः। तथा च स वा एष महानज आत्मा योऽयं विज्ञानमयः प्राणेषु इत्येवं जातीयका जीवविषयाः विभुत्ववादाः श्रौताः स्मार्ताश्च समर्थिताः भवन्ति। श्रुतौ स्मृतौ च ये विभुत्वव्यपदेशाः भवन्ति ते समर्थिताः भवन्ति इति। एवञ्च इदानीं ततो गत्वा इदं ज्ञातव्यम्, अस्मिन् अधिकरणे जीवस्य परिमाणं विभुपरिमाणमिति तत् किं व्यावहारिकमेव परिमाणं किम् इति विचार्यमाणमस्ति। व्यावहारिकं परिमाणं विभुपरिमाणमेव वक्तव्यम् इति। पूर्वपक्षिणा उक्तं पारमार्थिकं विभुत्वमस्तु तदादाय ऐक्यादिव्यपदेशाः योज्यन्तां, व्यावहारिकं तु अणुत्वमेव वक्तव्यमिति। तथा न, व्यावहारिकं परिमाणं विभुत्वम् इति वक्तव्यं। तर्हि पारमार्थिकं परिमाणं किम् इति पृष्टे पारमार्थिकं परिमाणम् इति नावश्यकं। परमात्मनः अपि पारमार्थिकं किञ्चित् परिमाणमिति नास्ति एव। तदेव पारमार्थिकं परिमाणमिति कस्यचित् परिमाणस्य अपेक्षा नास्ति। अतः व्यावहारिकं तु परिमाणं यदा विचार्यते तदा विभुत्वमेव तद् वक्तव्यं। परब्रह्मणोऽपि तथैव जीवस्यापि तथैव इति। प्रातिभासिकम् अणुत्वं वक्तुं शक्यते वा इति विचार्यमाणे अणुत्वं प्रातिभासिकं सम्भवति वा इत्युक्ते तदपि न सम्भवति इति वक्तव्यं। यतोहि प्रातिभासिकस्य अणुत्वस्य कल्पने किं प्रमाणमस्ति? प्रातिभासिकस्यापि पदार्थस्य कल्पकम् अपेक्षते। कल्पने प्रमाणं नाम कल्पकं किं? कस्य अन्यथानुभवत्या कस्य अनुभवस्य उपपादनाय प्रातिभासिकम् अणुत्वं वक्तव्यं? कस्यापि अनुभवस्य उपपादनाय न उपयुज्यते इत्येव न, अनुभवविरुद्धमेव तद्भविष्यति। जाह्नवीहृदनिमग्नस्य सर्वाङ्गीणशैत्योपलब्धिविरुद्धं भविष्यति तत् अणुत्वकल्पनम्। एवञ्च अणुः अस्मि इति कस्यापि अनुभवो नास्ति। वर्तते अनुभवः अहं परिच्छिन्नः इति। अहम् इहैव अस्मि। भामत्याम् उद्धृतं वाक्यम्, अहम् इहैव अस्मि सदने जानानः इति। अहम् इहैव अस्मि इति अस्ति। इहैव इत्यस्य कोऽर्थः? शरीरं यत्र अस्ति तत्र इति। तर्हि अनेन अयम् अनुभवस्तु शरीरपरिच्छिन्नत्वानुभवः, स तु वर्तते। एतदन्यथानुपपत्या यदि किञ्चित् प्रातिभासिकं कल्पनीयं तर्हि परिच्छिन्नत्वं कल्प्यताम्। परिच्छिन्नपरिमाणवत्वं तत् किं परिच्छिन्नत्वम् इत्युक्ते शरीरपरिच्छिन्नत्वं, शरीरादिना परिच्छिन्नत्वं। शरीरपरिच्छिन्नत्वम् इत्येव वा भवतु। शरीरपरिच्छिन्नत्वं प्रातिभासिकं कल्पयितुं शक्यते। एवञ्च अन्ततो गत्वा शरीरपरिमाणं जीवस्य
कल्प्यते चेदपि अणुपरिमाणवत्वकल्पने न किमपि प्रमाणं वर्तते शरीरपरिमाणवत्वं कल्प्यतां कल्प्यमानं सत् प्रातिभासिकं कल्पनीयं व्यावहारिकं तु न यतोहि नाहं परिच्छिन्नः इति निर्णयाय ब्रह्मज्ञानस्य अपेक्षा नास्ति इति कृत्वा ब्रह्मज्ञान अतिरिक्तबाध्यत्वम् आगतं ब्रह्मज्ञान अतिरिक्तेन ज्ञानेन बाध्यत्वं चेत् प्रातिभासिकमिति वक्तव्यम् अतः प्रातिभासिकं परिच्छिन्नपरिमाणवत्वं यदि कल्प्यते तर्हि तेन विरोधो नास्ति पारमार्थिकं तु परिमाणमेव नापेक्षते व्यावहारिकं तु तर्हि किं परिमाणमिति पृष्टे विभुत्वमिति वक्तव्यम् अतः विभुपरिमाणो जीवः इति निर्णेतव्यम् इति आशयः परमात्मैक्यान्यथानुपपत्या विभुपरिमाणं स्वीक्रियते एवमेव खलु एवम् इति अनेकाः युक्तयः सन्ति श्रुतिरप्यस्ति स वा एष महान् अज आत्मा इति उपपत्तिश्च वक्तुं शक्यते महान् इति शब्दः वर्तते महान् इति महत्परिमाणं बोधयति इति वदामः अन्यथा नेतुं शक्यते वा इति पृष्टे नाम इदानीम् एतत् सर्वं परोक्षज्ञानं जनयति अपरोक्षभ्रमः वर्तते अस्माकं कः अपरोक्षभ्रमः परिच्छिन्नः इति अहं परिच्छिन्नः इति प्रत्यक्षमस्ति अस्तु तर्हि अपरोक्षभ्रमः परोक्षज्ञानेन कथं निवर्तेत तत्र परोक्षबाधो भवत्येव पर्याप्तं परोक्षज्ञानेनापि परोक्षः बाधः भवत्येव परोक्षः बाधः पर्याप्तः तदादायापि प्रातिभासिकत्वं वक्तुं शक्यते उच्छेदः अपेक्षते इति नास्ति इति भवदुक्तरीत्या मूलोच्छेदः नापेक्षते इदानीमपि इमां श्रुतिं श्रुत्वा तस्य तात्पर्यम् अवगत्य अनन्तरमपि अहं परिच्छिन्नः इति मम अनुभवः अनुवर्तते इति खलु भवतः विचारः अनुवर्तताम् व्यावहारिकत्वं किं व्यावहारिकत्वं नावश्यकं प्रातिभासिकत्वं खलु परिच्छिन्नत्वस्य आवश्यकं तावदेव परिच्छिन्नपरिमाणवत्वं प्रातिभासिकं वर्तते तत्र तत् कथं निवर्तते इति उच्यते इदानीम् इदं रजतम् इति अपरोक्षभ्रमः नेदं रजतम् इति किम् अपरोक्षज्ञानेनैव खलु निवर्तेत सत्यं निवृत्तिर्नाम उच्छेदः भ्रमस्य उच्छेदस्तु अज्ञानेन सह इदानीं किं भवति अज्ञानेन सह इत्यपि न सम्यक् अज्ञानमपि किञ्चित् निवर्तते एव परोक्ष उपदेशः सर्वथा व्यर्थः इति न परोक्ष उपदेशेन अज्ञानं न निवर्तते इत्यपि न अज्ञानमपि निवर्तते तर्हि किम् इदम् उच्यते इति पृष्टे अज्ञानं किम् अज्ञानम् इति चेत् तत्र द्वेधा उच्यते खलु असत्वापादकमज्ञानम् अभानापादकमज्ञानमिति तत्र असत्वापादकमज्ञानं निवर्तते एव परोक्षज्ञानस्य यत् कार्यं तद्भवत्येव एवं परोक्षज्ञानमपि किञ्चित् अज्ञानं निवर्तयति किल एतावता अपरोक्षभ्रमस्य उच्छेदलक्षणः बाधः न भवति उच्छेदलक्षणः बाधः कदा स्यात् इत्युक्ते सर्वथा उच्छेदः अज्ञानेन सह उच्छेदः सः न भवति अज्ञानेन सह उच्छेदः इत्युक्ते तत्र केन अज्ञानेन सह अभानापादक अज्ञानेन अभानापादक अज्ञानेन सह उच्छेदस्तु न भवति कदाचित् अतः भानं पुनः सम्भाव्यते पुनः भासते इति अस्तु एतत् विषये पश्चात् पश्यामः तत्र प्रक्रियासम्बन्धी विषयः इदानीम् अत्र परोक्षज्ञानं तु वर्तते अस्माकं श्रुतिबलात् श्रुतेश्च अर्थः अन्यथा नेतुं शक्यते वा इति पृष्टे न शक्यते यतः उपपत्तिसहकृता श्रुतिरस्ति अत्र महान् इति श्रुतिः महत्त्वं बोधयति तच्च महत्त्वम् अवश्यं स्वीकर्तव्यम् इत्यत्र उपपत्तिश्च वर्तते अणुत्वस्वीकारे न कापि उपपत्तिः इति कृत्वा अणुत्वपरा या श्रुतिः भवता उदाहृता पूर्वपक्षिणा सा अन्यथा नेतुं शक्यते अणुत्वसमर्थनेन किमपि प्रयोजनं नास्ति इति अनुभवोपि नास्ति अहम् अणुः इति कस्यापि अनुभवो नास्ति एवञ्च भ्रमात्मक अनुभव अन्यथा अनुपपत्यापि अणुत्वं न वक्तव्यं भ्रमात्मकम् अनुभवम् आदाय अपि अणुत्वं नावश्यकं न वक्तव्यं भ्रमात्मकोपि तथा अनुभवो नास्ति अहम् अणुः इति कस्यापि भ्रमोपि नास्ति अहं परिच्छिन्नः इति वर्तते अणुः इति भ्रमो नास्ति अतः
अणुत्ववादाः ये भवन्ति ते सर्वे तत्र अणुत्ववादास्तु यत्र विभुत्वेन सह अणुत्वं श्रुतं तस्य उपयोगः एव नास्ति। अणोरणीयान् महतो महीयान् इत्यत्र अणुत्वं श्रुतम् इति उक्त्वा प्रयोजनं नास्ति, यतः अनुपदमेव महतो महीयान् इत्यस्ति। तस्मात् परिमाणद्वयविलक्षणत्वमेव परिमाणद्वयशून्यत्वमेव उच्येत। अन्ततो गत्वा सर्वम् औपाधिकम् इत्येव पर्यवस्येत्। अतः तादृशं वाक्यं नैव उपयोक्तव्यं। यदि उपयुज्यते तर्हि पूर्वपक्षिणा किं वाक्यं प्रदर्शनीयं? एषोऽणुरात्मा चेतसा वेदितव्यः इत्यादि वाक्यं वक्तव्यं। तत्रापि एषोऽणुरात्मा इत्यस्ति, इदं च अणुत्वं सूक्ष्मत्वरूपम् इति व्याख्यातुं शक्यते, अन्यथा नेतुं शक्यते। यतोहि चेतसा वेदितव्यः इत्युक्तं। चेतसा एव संस्कृतेन चेतसा वेदितव्यत्वं कुत्र प्रयोजकम् इत्युक्ते सूक्ष्मत्वे प्रयोजकं, न तु अणुपरिमाणवत्वे। अणुपरिमाणवत्वम् अस्ति चेत् चेतसा वेदितव्यत्वम् इति किञ्चित् तत्र प्रयोज्यप्रयोजकभावो नास्ति। अतः विशिष्य तद्वाक्यं परिमाणं बोधयितुम् आगतम् इत्यपि नास्ति, अन्यथा नेतुं च शक्यते इति कृत्वा सूक्ष्मत्वम् अभिप्रेत्य तथा उक्तम्। ये तत्र अणुपरिमाणं वदन्ति तैरपि परमाणोः यत् परिमाणं तदेव परिमाणम् इति रीत्या वक्तुं न शक्यते। यतोहि परमाणोः यत् परिमाणं तदेव परिमाणं जीवस्यापि यदि स्यात् तर्हि तस्य चैतन्यं नैव उपलभ्येत, यत्र स्थितं तत्रापि नोपलभ्येत। पूर्वपक्षिणा कथम् उक्तं? शरीरे क्वचित् स्थितः जीवः तस्य चैतन्येन सर्वत्र व्याप्नोति। चैतन्यं नाम किञ्चित् गुणिनं विहायापि गुणः अन्यत्र गच्छति इति वा, यथा कथञ्चित् योजनीयमिति उक्तं पूर्वपक्षिणा। चैतन्यरूपः धर्मः सर्वत्र त्वक्सम्बन्धात् सर्वत्र व्याप्नोति इत्यादिकम् उक्तं। तदपि लोकविरुद्धमेव कल्पनं। कल्पनेपि दोषो वर्तते। कथञ्चित् तत् कल्पनस्वीकारेपि तदपि निरूपयितुं न शक्येत, यतोहि स्वस्थाने वा तस्य प्रकाशः अपेक्षते खलु। इदानीं परमाणोः यत् परिमाणं तत् तुल्यत्वम् आगतं चेत् उच्यते चेत् तवापि क्लेश एव। अतः किं वक्तव्यं? त्वयापि परमाणुतुल्यपरिमाणवत्वं न वक्तव्यम् इति स्थिते अणुत्वम् इति यथाश्रुतं वैशेषिकाद्युक्तम् अणुत्वं न, किन्तु सूक्ष्मत्वम् इत्यभिप्रायः इति त्वयापि वक्तव्यम् आपतति अन्ततो गत्वा। तच्च ममापि न विरुध्यते इति। सूक्ष्मत्वमस्ति, सूक्ष्मत्वं परिमाणकृतमेव वक्तव्यम् इति नास्ति। परिमाणकृतमपि सूक्ष्मत्वं किञ्चिदंशेन अस्ति। तत्र अणोः यत् परिमाणं पारिमाण्डल्यं तदेव वक्तव्यम् इत्यत्र किमपि मानं नास्ति। तत् अनुभवविरुद्धं च भवति। अनुभवस्य लोकानुभवस्य उपपादनेपि असमर्थं भवति, अयोग्यं भवति। अतः लोकानुभवसमर्थनाय यदि वक्तव्यं तर्हि भवदुक्तपक्षः न स्वीकर्तुं शक्यते इति अर्थः। अन्ततो गत्वा सूत्रेण एतत् सर्वं साक्षात् नोच्यते। सूत्रं तु किं करोति? तद्गुणसारत्वात् तु तद्व्यपदेशः प्राज्ञवत्। तत्र विभुत्वे स्थिते अणुत्ववादाः कथं योजनीयाः इति केवलं सूत्रकारः प्रदर्शयति। अग्रे सूत्रार्थवर्णनं भविष्यति, तदा पश्यामः। न च अणोर्जीवस्य सकलशरीरगता वेदना उपपद्यते। यदि अणुः जीवः स्यात् तर्हि सकलशरीरगता वेदना संवेदनं कथम् उपपद्यते? न स्यादिति। त्वक्सम्बन्धात् स्यादिति चेत् इति शङ्का कृता। न, कण्टकतोदनेपि सकलशरीरगतैव वेदना प्रसज्येत। कण्टकतोदनं जातं पादे, तदानीं पादे एव वेदना, अन्यत्र वेदना नास्ति किल। परन्तु त्वक्सम्बन्धवशादिति भवता उच्यते चेत् कण्टकतोदनवत् पाद अवच्छिन्नस्य त्वचः, अवच्छिन्नायास्त्वचः सर्वशरीरसम्बन्धो वर्तते इति कृत्वा समानन्यायेन सर्वशरीरे वेदना स्यात्। सा एव वेदना सर्वशरीरे स्यात्। यादृशी वेदना पादे वर्तते सा वेदना सकलशरीरेपि स्यात् इति आपत्तिः। एतदेव मया पृष्टमस्याः आचार्य। नाम पादस्य तत्र गङ्गायां स्थापनेन अत्रैव शैत्यम् अनुभूयते, न तु सर्वशरीरावच्छेदे। तदेव सदृशमस्ति। तदेव कण्टकतोदनेपि सकलशरीरगतैव वेदना प्रसज्येत।
त्वक्कण्टकयोर्हि संयोगः कृत्स्नायां त्वचि वर्तते त्वगिन्द्रियम् एकम् इति कृत्वा त्वक्कण्टकयोर्हि संयोगः कृत्स्नायां त्वचि वर्तते त्वक् च कृत्स्नशरीरव्यापी व्यापिनी इति कृत्वा सर्वशरीरे वेदना स्यात् पादतले एव तु कण्टकनुन्नो वेदनां प्रतिलभते अनुभवविरोधः भवति इति अस्माकम् अनुभवस्तु एवं नास्ति पादतले एव तु कण्टकनुन्नः इति वा पाठः वेदनां प्रतिलभते न अन्यत्र इति इदानीं पश्यन्तु आत्मनश्चेत् आत्मा विभुश्चेत् अयं दोषः परिह्रियते वा इति प्रष्टव्यम् आत्मा विभुश्चेत् सर्वशरीरव्यापी भवति इदानीमपि अयं दोषः स्याद्वा सिद्धान्तिनामुपरि कण्टकतोदने पादे एव वेदना इति न स्यात् सर्वशरीरे वेदना स्यात् कुतः वेदिता आत्मा सर्वशरीरे व्यापी वर्तते सर्वशरीरव्यापी वर्तते विभुत्वपक्षे वेदिता यः आत्मा ज्ञाता सः सर्वस्मिन् शरीरे व्याप्तः इति कृत्वा शरीरेण सह आत्मनः सम्बन्धात् इयम् आपत्तिः सिद्धान्तिनः अपि भवति इति पृष्टे किं ब्रूयात् किं वक्तव्यम् इति चेत् तथा न तत्र सर्वशरीरे व्याप्तस्यापि आत्मनः पादाद्यवच्छेदेन कण्टकतोदने जाते पादाद्यवच्छेदेन वेदना भवति पादाद्यवच्छिन्ने मयि वेदना वर्तते इत्येव अनुभवः इति उपपादनीयम् इति वक्तव्यं सिद्धान्तिना एवं चेत् मया अपि वक्तुं शक्यते इति पूर्वपक्षिणा प्रष्टव्यं पादावच्छेदेन इत्युक्ते त्वगिन्द्रियं तु सर्वशरीरव्यापी तथापि पादावच्छेदेनैव वेदना भवति इति उपपादयितुं न शक्यते वा इत्युक्ते न शक्यते यतोहि किं भवति वेदनसाधनं सर्वशरीरव्याप्तं वेदनसाधनस्थाने त्वया त्वगिन्द्रियं कल्प्यते वेदिता न भवति त्वगिन्द्रियं किन्तु वेदनसाधनं तर्हि वेदनसाधनस्य सर्वशरीरव्याप्तत्वे वेदनापि सर्वशरीरे स्यात् सा आपत्तिः तव भवति मम न भवति यतः अहं वेदितुः आत्मनः सर्वशरीरव्यापित्वम् उक्तवान् न तु वेदनसाधनस्य एवञ्च वेदनसाधनं शरीरे एकदेशेन परिच्छिन्नम् इति कृत्वा तत्रैव वेदना जायते वेदितुः मम वेदिता अहं पादावच्छेदेन वेदनाम् अनुभवामि इति वेदितुः मम सर्वशरीरव्याप्तत्वेपि मम वेदनसाधनम् एकदेशावच्छेदेनैव वर्तते इति कृत्वा तदवच्छेदेनैव मम वेदना इति मया उपपादयितुं शक्यते परन्तु वेदनसाधनमेव त्वया सर्वशरीरव्यापी किञ्चित् साधनं स्वीकृतं तर्हि सर्वशरीरेपि कुतः वेदना न स्यात् इत्यादि क्लेशाः तवैव भवन्ति मम नास्ति इति वक्तव्यं न च अणोर्गुणव्याप्तिरुपपद्यते एतदुपरि यत् पूर्वपक्षिणा यद्यदुक्तं सर्वम् असङ्गतमेव इति वक्तव्यम् अणोः गुणव्याप्तिः अणोः जीवस्य गुणः सर्वत्र व्याप्तः इति कृत्वा शैत्याद्युपलब्धिः सर्वाङ्गीणशैत्याद्युपलब्धिः उपपादिता भवता एतत्तु न शक्यते इति खण्डनं क्रियते गुणस्य गुणिदेशत्वात् गुणस्तु गुणिनं त्यक्त्वा अन्यत्र गच्छति इति वक्तुं न शक्यते कुतः गुणत्वमेव हि गुणिनम् अनाश्रित्य गुणस्य हीयेत यदि गुणिनम् अनाश्रित्य वर्तते तर्हि तस्य गुणत्वमेव हीयेत सः गुणः इति कथनं केवलं पारिभाषिकं स्यात् प्रदीपप्रभायाश्च द्रव्यान्तरत्वं व्याख्यातं तदा एव उक्तं प्रदीपप्रभा च गुणो न किन्तु द्रव्यान्तरं तत्र सः न्यायः न योजनीयः इति तत्रैव उक्तं गन्धोऽपि गुणत्वाभ्युपगमात् स्वाश्रये एव सञ्चरितुमर्हति इति पुष्पगन्धन्यायः उक्तः सोऽपि असङ्गतः कुतः गन्धोऽपि गुणः खलु गुणत्वाभ्युपगमात् स्वाश्रये एव स्थातुमर्हति अन्यथा गुणत्वहानिप्रसङ्गात् तत्र पुष्पस्य सूक्ष्माः कणाः गच्छन्ति इत्येव वक्तव्यम् ईषत् तत्र पुष्पस्य दिनद्वयं वायुसम्बन्धे जाते ईषत् मलानता अनुभूयते एव तदस्त्येव तत्र लोकानुभवस्य अनुगुणमेव तत् यतः अनेके
पुष्पसम्बन्धिनः अवयवाः वायुना नीताः एव। तत्र आरम्भक अवयवाः नीताः इति नापेक्ष्यन्ते। यदि आरम्भक अवयवाः एव वायुना नीताः स्युः तर्हि पुष्पस्य भङ्गो भविष्यति। तत् मास्तु, नापेक्षते। तत्र गन्धवन्तः अनेके अवयवास्तत्र सन्ति। तेषु केचित् पुष्पारम्भकाः, केचित् तु आरब्धे पुष्पे पश्चादुत्पन्नाः, अथवा तत्र तेषामपि आरम्भकत्वम् उच्यते इति स्वीकार्येपि तत्र स्थूलं यत् पुष्पस्य रूपं दृश्यते तदारम्भकाः अवयवाः वायुना न नीताः इति स्थिते पुष्पं तथैव प्रत्यभिज्ञायते। परन्तु अस्माभिः द्रष्टुम् अशक्याः तत्र अनेके कणाः ततः वायुना नीताः इत्येव कल्पनीयं गन्धवन्तः अवयवाः। तथैव वक्तव्यम्। आश्रयं विना गुणः अन्यत्र गच्छति इत्यादिकं न वक्तव्यम् इति। अन्यथा गुणत्वहानि प्रसङ्गात्। तथा चोक्तं द्वैपायनेन उपलभ्याप्सु चेत् गन्धं केचित् ब्रूयुनर अनैपुणाः पृथिव्यामेव तं विद्यात् अपो वायुं च संश्रितम्। इदं श्रुतं वा? न श्रुतं वा? तथा न श्रुतमेव। सिद्धान्तलेशसङ्ग्रहे द्वितीयपरिच्छेदे उदाहृतं, विस्मृतं। तत्र अस्ति पश्यन्तु, इदानीं स्मरणे आगच्छति। अत्र किं भवति, सिद्धान्तलेशसङ्ग्रहे एतदर्थं नोक्तं, तत्र अन्यार्थम् उक्तं। तत्र युक्त्या अस्माभिः कस्य कः गुणः इति सर्वथा निश्चेतुं न शक्यते, उपदेशमुखेनैव निर्धारणीयम्। अन्यथा आकाशस्यापि नैल्यं नास्ति इति अस्माभिः कदाचित्, यदि तर्कः तदुपरि तर्कः तदुपरि तर्कः इत्येवं तर्कप्रक्रिया आश्रीयते, केवलेन तर्केण अस्माभिः आकाशस्य निरूपत्वमपि कदाचित् निरूपयितुं न शक्यते इत्येकः प्रसङ्गः आगतः। तत्र इदम् उद्धृतम्। उपलभ्याप्सु चेत् गन्धं केचित् ब्रूयुरनैपुणाः अप्सु गन्धमुपलभ्य केचित् अनिपुणाः वदेयुः किं जलं गन्धवत् इति वदेयुः। परन्तु वस्तुस्थितिः तथा नास्ति। पृथिव्यामेव तं विद्यात् अपो वायुं च संश्रितम्। अपः गन्धवत्यः अथवा वायुः गन्धवान् इति प्रतीतिरस्ति चेत् संश्रयमात्रेण स्वाश्रयसंयुक्तत्वसम्बन्धेन तत्र गन्धवत्वं नाम गन्धवत्वम् अस्ति इत्यर्थो न, गन्धवत् संयोगो वर्तते इत्येव अर्थः। स्वाश्रयसंयुक्तत्वसम्बन्धेन गन्धो वर्तते इति तार्किकाणां भाषामात्रं तत्। अर्थः कः इत्युक्ते गन्धाश्रयेण सह जलस्य संयोगो वर्तते इत्येव। तर्हि जले गन्धो नास्ति इत्येव अवगन्तव्यं। तथापि लोके प्रतीतिरस्ति इत्येतावन्मात्रेण तस्यैव गुणः इति न निर्णेतव्यम् इति। कुतः इत्युक्ते स्वाश्रयं विहाय अन्यत्र गुणाः न गच्छन्ति इत्येव। अन्यथा अत्रापि स्वाश्रयं विहाय गन्धः जले आगतः इत्येव उच्यते। समवायसम्बन्धेनैव गन्धः आगतः इति नोच्यते खलु। तस्मात् स्वाश्रयं विहाय अन्यत्र गुणः गच्छति इत्येव एतदेव अनुपपन्नम्। यदि च चैतन्यं जीवस्य समस्तं शरीरं व्याप्नुयात् न अणुर्जीवः स्यात्। चैतन्यमेव ह्यस्य स्वरूपम् अग्नेरिव औष्ण्यप्रकाशो नात्र गुणगुणिविभागो विद्यते इति। इदमपि युक्त्यन्तरं। यदि चैतन्यं जीवस्य समस्तं शरीरं व्याप्नुयात् न अणुर्जीवः स्यात्। यदि शरीरं यतः भवदुक्तरीत्या चैतन्यं सर्वत्र शरीरे व्याप्नोति, जीवस्तु न व्याप्नोति इति भवता उक्तं, तदपि असङ्गतमेव। चैतन्यं व्याप्नोति इत्युच्यते चेत् चैतन्यस्य जीवापेक्षया अत्यन्तभिन्नत्वमेव नास्ति, तत् स्वरूपं तस्य इति कृत्वा चैतन्यस्य यदि सर्वशरीरव्याप्तिः अनुभवसिद्धा तर्हि तदभिन्नस्य जीवस्यापि सर्वशरीरव्यापकत्वं वक्तव्यं, तथा च अणुत्वं प्रत्याख्यातव्यम्। अस्तु तर्हि शरीरपरिमाणवत्वम् इत्युक्ते तदपि न। परिमाणत्वं च पूर्वमेव प्रत्याख्यातम् आत्मनः। परिशेषात् विभुर्जीवः, तर्हि विभुत्वं युक्त्या एव निर्णेतव्यं। श्रुतिश्च वर्तते इति कृत्वा युक्तिसहकृता सा श्रुतिः। का श्रुतिः? स वा एष महान् इति श्रुतिः।
सा अन्यथा न नेतव्या। किन्तु व्यावहारिकं परिमाणं जीवस्य किम् इति पृष्टे विभुपरिमाणम् इत्येव वक्तव्यं। परिच्छिन्नत्वं तु आरोपितम् इति। अणुत्वं च नैव आरोपितम् इत्युक्ते परोक्षभ्रमान्यथानुपत्या यदि आरोप्यते आरोप्यतां तावदेव। स्वारसिकानुभवः अन्यथानुपत्या न आरोपणीयम्। आरोपस्य तु प्रातिभासिकारोपो न भवति इति तु तात्पर्यं न अस्माकमपि। यथा कस्यचित् वादिनः अणुर्जीवः इति भ्रमो वर्तते चेत् तादृशभ्रमवशात् आरोप्यतां तावदेव। लोकानुभवस्य सामान्य अनुभवः सार्वजनीन अनुभवसमर्थनाय प्रातिभासिकमपि अणुत्वं न कल्पनीयं। प्रातिभासिकम् अणुत्वं न कल्पनीयमित्युक्ते सार्वजनीन अनुभव अन्यथानुभवत्या कल्पनीयमिति नास्ति। अतः सार्वजनीन अनुभवस्तु अणुत्वानुभवो नास्ति। परोक्षभ्रमोऽपि यदि प्रातिभासिकत्वकल्पकः तर्हि कल्पयितुं शक्यते। कस्यचित् तथा अणुत्वभ्रमो वर्तते चेत् परोक्षभ्रमः अयम्। अणुरहम् इति अपरोक्षभ्रमोऽपि नास्ति। अतः अपरोक्षभ्रमान्यथानुभवत्या अणुत्वकल्पनं न शक्यते, प्रातिभासिकमपि कल्पयितुं न शक्यते इत्येव कथनस्य तात्पर्यं। वस्तुतस्तु व्यवहाररीत्या जीवस्य विभुत्वमेव परिमाणम् इति वक्तव्यम्। एतावत्पर्यन्तम् उत्सूत्रं सिद्धान्तम् उक्त्वा अनन्तरं सूत्रार्थो योजनीयः। सूत्रं कुत्र प्रवर्तते इत्युक्ते एवं विभुत्वे स्थिते कथं तर्हि अणुत्वादिव्यपदेशः कथम् इति प्रश्नस्य उत्तरं वक्तुं तद्गुणसारत्वात् तु तद्व्यपदेशः इति। तस्याः बुद्धेः गुणाः तद्गुणाः अन्तःकरणस्य तद्गुणाः इत्युक्ते तस्य अन्तःकरणस्य अथवा बुद्धेः गुणाः तद्गुणाः इच्छा द्वेषः सुखं दुःखम् इत्येवमादयः तद्गुणाः। सारः प्रधानं यस्य आत्मनः संसारित्वे सम्भवति सः तद्गुणसारः, तस्य भावः तद्गुणसारत्वम्। आत्मनः संसारित्वे सुखदुःख इच्छाद्वेषादिमत्वं खलु संसारित्वं जीवस्य। आत्मनः संसारित्वे उपपादनीये कथम् उपपादनीयम्? अन्तःकरणधर्म अध्यासमादाय उपपादनीयम् इति शास्त्रप्रक्रिया। तथा च अन्तःकरणगुणसारत्वात् गुणप्रधानत्वात् जीवात्मा संसारी इति व्यपदिश्यते इति आशयः। तद्गुणसारत्वात् संसारित्वे सम्भवति तद्गुणसारः, सम्भवति सः तद्गुणसारः। अन्तःकरणगुणप्रधानः इत्यर्थः। संसारी जीवः अन्तःकरणगुणप्रधानः। आध्यासिकसम्बन्धेन आध्यासिकतादात्म्यसम्बन्धेन अन्तःकरणगुणप्रधानः अयम् इति कृत्वा तथा व्यपदिश्यते इत्यर्थः। अन्तःकरणगुणप्रधानत्वात् आरोपितत्वसम्बन्धेन अन्तःकरणगुणप्रधानत्वात् इत्यर्थः। कस्य अर्थः? तद्गुणसारत्वात् इत्यस्य अर्थः। तद्व्यपदेशः अणुत्वव्यपदेशः। न हि बुद्धेर्गुणैर्विना केवलस्य आत्मनः संसारित्वमस्ति। बुद्ध्युपाधिधर्माध्यासनिमित्तं हि कर्तृत्वभोक्तृत्वादिलक्षणं संसारित्वम् अकर्तुः अभोक्तुश्च असंसारिणः नित्यमुक्तस्य सतः आत्मनः। तस्मात् तद्गुणसारत्वात् बुद्धिपरिमाणेन अस्य परिमाणव्यपदेशः इति। केवलम् अणुत्वव्यपदेशः इत्येव न। जीवस्य यत्किञ्चित् परिमाणं व्यपदिश्यमानं बुद्धिगुणमादाय वक्तव्यं। विभुपरिमाणं विहाय परिच्छिन्नपरिमाणं यत्किञ्चित् उच्यमानं तद् बुद्धिगुणमादाय वक्तव्यं। बुद्धेः परिमाणमादाय वक्तव्यं। शरीरम् इत्यपि न बुद्धिगुणमादाय वक्तव्यं। बुद्धेः परिमाणमादाय वक्तव्यं। बुद्धिपरिच्छेदात् परिच्छिन्नः इति। तस्मात् तद्गुणसारत्वात् बुद्धिपरिमाणेन अस्य परिमाणव्यपदेशः तदुत्क्रान्त्यादिभिश्च अस्य उत्क्रान्त्यादिव्यपदेशः न स्वतः। अन्तःकरणस्य उत्क्रान्त्या अयमपि उत्क्रान्तः इति व्यपदेशो भवति, स्वतस्तु न। तत्र इदमपि वक्तुं शक्यते, प्रतिबिम्बवादे उत्क्रान्त्यादीनाम् उपपादने कोऽपि क्लेशो नास्ति। यतः बुद्ध्यवच्छिन्नः इत्येतावन्मात्रं न, अवच्छेदिकायां बुद्धौ कश्चित् प्रतिबिम्बो वर्तते। बुद्धिः यदा लोकान्तरं गच्छति तत्र सः प्रतिबिम्बोऽपि गच्छति इति कृत्वा
सः प्रतिबिम्बः खलु जीव इत्युच्यते, तस्मात् तस्यापि गमनं सम्भवति, लोकान्तरं गच्छति इत्यर्थः वक्तुं शक्यते। इदानीं तस्य प्रतिबिम्बस्यैव जीवत्वं चेत् तस्य प्रतिबिम्बस्य किं परिमाणम् इति प्रष्टव्यं। तस्य जीवत्वादेव विभुपरिमाणम् इति उत्तरं वक्तव्यं। परिच्छिन्नत्वम् अनुभूयते इत्युक्ते बुद्धिगुणमादाय कल्पितम् इति वक्तव्यं, तावदेव। एवञ्च प्रतिबिम्बवादे लोकान्तरगतिः निरूपयितुं सौकर्यमस्ति इति तु प्रसिद्धं। तथा च बालाग्रशतभागस्य शतथा कल्पितस्य च भागो जीवस्य विज्ञेयः स च आनन्द्याय कल्पते इति अणुत्वं जीवस्य उक्त्वा तस्यैव पुनरानन्द्यमाह इति। पूर्वपक्षे इदं वाक्यम् उद्धृतं, परन्तु स च आनन्द्याय कल्पते इत्यंशः आच्छादितः। तद् न वक्तव्यं खलु पूर्वपक्षकाले। सिद्धान्तकाले इदानीं सिद्धान्तनिरूपणकाले सः अंशः बहिरानीयते। तत्र किमस्ति, प्रथमतः अणुत्वं जीवस्य उक्त्वा तस्यैव आनन्द्यम् आह, स च आनन्द्याय कल्पते इति। तच्च एवमेव समञ्जसं स्यात् यदि औपचारिकम् अणुत्वं जीवस्य भवेत्, पारमार्थिकञ्च आनन्द्यं, न ह्युभयं मुख्यम् अवकल्पेत। पारमार्थिकञ्च आनन्द्यमित्युक्तं, पारमार्थिकमित्युक्ते लौकिकपारमार्थिकमित्यर्थः, व्यावहारिकमित्येव। न हि उभयं मुख्यम् अवकल्पेत, न च आनन्द्यम् औपचारिकम् इति शक्यं विज्ञातुं सर्वोपनिषत्सु ब्रह्मात्मभावस्य प्रतिपिपादयिषितत्वात्। एवञ्च ब्रह्मणः यत् व्यावहारिकं परिमाणं तदेव जीवस्यापि व्यावहारिकं परिमाणं वक्तव्यं। व्यावहारिकमिति शब्दोऽपि नावश्यकः, यत् परिमाणं वक्तव्यं तदेव वक्तव्यमिति। परिमाणम् इति उच्यमानं सदैव व्यावहारिकमेव भवति, तत् विशिष्य वक्तव्यमिति नास्ति। व्यावहारिकं परिमाणमिति उच्यते चेदेव श्रोतॄणां क्लेशो भवति, यतः पारमार्थिकं परिमाणम् अन्यत् किमपि अस्ति वा इति पुनः शङ्का स्यात्। अतः यत् प्रसिद्धं परिमाणं वक्तव्यं, तत् परमात्मनः यत् प्रसिद्धं परिमाणं श्रुतौ तदेव जीवस्यापि वक्तव्यम्। तथा इतरस्मिन् अपि उन्माने बुद्धेर्गुणेन आत्मगुणेन चैव आराग्रमात्रो ह्यवरोऽपि दृष्टः इति च बुद्धिगुणसम्बन्धेनैव आराग्रमात्रतां शास्ति न स्वेनैवात्मना इति। स्वभावतः तस्य विभुत्वं स्थितम्, अतः आराग्रमात्रत्वं बुद्धिगुणेन उक्तम्। आराग्रमात्रः अवरोऽपि दृष्टः, अवरत्वं तु स्वतः, आराग्रमात्रत्वं बुद्धिगुणेन इति। इदमपि श्रुतौ स्पष्टमेव। एषोऽणुरात्मा चेतसा वेदितव्यः इत्यत्रापि न जीवस्य अणुपरिमाणत्वं शिष्यते, न उपदिश्यते। परस्यैव आत्मनः चक्षुराद्यनवगाह्यत्वेन ज्ञानप्रसादगम्यत्वेन च प्रकृतत्वात्। तत्र चेतसा वेदितव्यः इत्यस्य अर्थः कः, अभिप्रायः कः? चक्षुरादि इन्द्रियेण वेदितुं न शक्यते इति। ज्ञानप्रसादः अपेक्षते। तत्र कारणापेक्षायाम् अणुः आत्मा इत्युक्तम्। अणुत्वमेव तत्र कारणम् इत्युक्ते अणुपरिमाणवत्वम् इत्यर्थो न, किन्तु सूक्ष्मत्वम् इत्यर्थः। कुतः? जीवस्यापि च मुख्य अणुपरिमाणत्वानुपपत्तेः। तन्मया कथमिति पूर्वमेव उक्तम्। यदि उच्येत अणुपरिमाणत्वं मुख्यमुच्येत तर्हि तस्य कोऽपि गुणः प्रत्यक्षसिद्धो न स्यात्। चैतन्यमपि प्रत्यक्ष वेद्यं न स्यात्। तस्मात् दुर्ज्ञानत्वाभिप्रायम् इदम् अणुत्ववचनम् उपाध्यभिप्रायं वा द्रष्टव्यम्। तथा प्रज्ञया शरीरं समारुह्य इत्येवञ्जातीयकेष्वपि भेदोपदेशेषु बुद्ध्यैव उपाधिभूतया जीवः शरीरं समारुह्य इत्येवं योजयितव्यम्। प्रज्ञया इत्युक्ते प्रज्ञाबुद्धेर्गुणः इति। प्रज्ञया शरीरं समारुह्य इत्युक्ते बुद्ध्यैव उपाधिभूतया जीवः शरीरं समारुह्य। प्रज्ञाशब्दः तत्र अन्तःकरणवृत्तेः धर्मी यदस्ति अन्तःकरणं तस्य सूचकः शब्दः प्रज्ञया। उपाधिना येन केनापि उपाधिना इत्यर्थः। उपाधिनिर्देशे तात्पर्यम्। एवं योजयितव्यम्
व्यपदेशमात्रं वा शिलापुत्रकस्य शरीरम् इत्यादिवत् अस्मिन् पूर्वोक्तयोजने यदि अनिच्छा वर्तते तर्हि योजनान्तरम् उच्यते। व्यपदेशमात्रं वा, व्यपदेशो नाम केवलं गौणव्यवहारमात्रम् इति, तत्र एकस्यैव भेदं विनापि भेदेन व्यवहारः, अयं व्यपदेशः इति उच्यते। वैयाकरणाः वदन्ति व्यपदेशिवद्भावः इति। भेदं विनापि भिन्नैव व्यपदेशः। घटस्य स्वरूपम् इत्युक्ते घट एव स्वरूपं, नाम स्वरूपम् अन्यत् इति नास्ति, तथापि घटस्य स्वरूपम् इति व्यपदेशः। भेदं विनापि भेदेन व्यपदेशः व्यपदेशशब्देन अत्र उच्यते। अतः व्यपदेशमात्रं शिलापुत्रकस्य शरीरम् इत्यादिवत्। इत्युक्ते इदानीं किं योजनं कृतं? प्रज्ञया शरीरं समारुह्य, नाम प्रज्ञा नाम स्वस्यैव स्वरूपम्। अत्र प्रज्ञाशब्देन बुद्धिवृत्तिरुच्यते वा अथवा जीवस्यैव स्वरूपभूता प्रज्ञा उच्यते वा इति विकल्पः। यदि बुद्धिवृत्तिरुच्यते तर्हि तत्र बुद्धिरूपस्य उपाधेः उपलक्षणमिदं सूचकमिदम् इति वक्तव्यम्। उपलक्षणमिति वा लक्षणया धर्मिग्राहकम् इति वा वक्तव्यं। धर्मिणः उपस्थापकं पदं प्रज्ञया इति पदम् इति वक्तव्यं। यदि तु प्रज्ञाशब्देन स्वरूपचैतन्यम् उच्यते तर्हि व्यपदेशभावे व्यपदेशमात्रमिदम् इति योजनीयं। कल्पनया तथा भेदं प्रकल्प्य प्रज्ञया शरीरं समारुह्य इत्युक्ते प्रज्ञा एव प्रज्ञा यस्य स्वरूपं स्वेनैव रूपेण स्वेनैव स्वरूपेण इत्यर्थः। एवं योजयितुं शक्यते। एवम् अभेदे तृतीया इति मास्तु, अभेदे तृतीया न। प्रज्ञया स्वरूपम् इत्युक्तौ न स्वरूपमिति पदं नास्ति किल अत्र। प्रज्ञया स्वरूपम् इति पदमस्ति चेत् अभेदतृतीया इति वक्तव्यं। प्रज्ञा स्वरूपभूतप्रज्ञा प्रज्ञाशब्देन उच्यते चेत् स्वरूपभूता प्रज्ञा प्रज्ञाशब्देन उच्यते चेत् प्रज्ञया, इदानीं कर्तरि तृतीया भवति। प्रज्ञाशब्देन बुद्धिरुच्यते चेत् करणे तृतीया भवति। एवं भेदः। यतोहि प्रज्ञाशब्देन स्वस्यैव स्वरूपम् उच्यते इति खलु आयातं द्वितीयपक्षे। द्वितीयव्याख्याने प्रज्ञाशब्देन स्वरूपभूता प्रज्ञा उच्यते, तर्हि प्रज्ञया इत्युक्ते स्वेनैव इत्यर्थः। तर्हि समारोहक्रियायाः कर्ता उच्यते इति कृत्वा कर्तरि तृतीया, नो चेत् करणे। उपाधिपरशब्दश्चेत् करणे तृतीया, एवं वक्तव्यम्। न ह्यत्र गुणगुणिविभागो विद्यते इत्युक्तं तदादाय गुणगुणिभावो नास्ति। प्रज्ञा एव तस्य स्वरूपं जीवात्मनः, गुणगुणिभावो नास्ति। हृदयायतनत्ववचनमपि बुद्धेरेव तदायतनत्वात्। हृदयायतनत्वमुक्तं, हृदये प्रतिष्ठितः, हृदि ह्यात्मा इत्यादिकम् उक्तं। तदपि कुतः? तदपि एवम् उपाधिकृतव्यपदेशः इत्येव। बुद्धेरेव तदायतनत्वात्, बुद्धिरेव तत्र आयतनम् इति कृत्वा हृदि स्थितः इति युज्यते। तथा उत्क्रान्त्यादीनामपि उपाध्यायत्ततां दर्शयति। कस्मिन्नहम् उत्क्रान्ते उत्क्रान्तो भविष्यामि, कस्मिन् वा प्रतिष्ठिते प्रतिष्ठास्यामि, स प्राणमसृजत। प्रश्नोपनिषदि प्रसिद्धम्। इदं वाक्यमपि किं सूचयति इत्युक्ते बुद्ध्याद्युपाधिकृतमेव उत्क्रमणम् इति स्पष्टीकरोति, सम्यक् स्पष्टीकरोति। अन्यथा कस्मिन् उत्क्रान्ते अहम् उत्क्रान्तो भविष्यामि इति किमर्थं वक्तव्यं? मम स्वयमेव उत्क्रमणं न भवति इति कृत्वा खलु। यदि स्वयमेव उत्क्रमणं भवति तर्हि कस्मिन् उत्क्रान्ते अहम् उत्क्रान्तः इति किमर्थं वक्तव्यम्? अतः अनेन व्यवहारेणापि ज्ञायते जीवस्य स्वतः उत्क्रमणं नैव निरूपयितुं शक्यते, बुद्ध्याद्युत्क्रमणकृतमेव उत्क्रमणं निरूपणीयम् इति। स प्राणमसृजत इति एवं प्राणशब्देन अत्र इन्द्रियाणि नाम सूक्ष्मशरीरस्य उपलक्षणं सूचकं तत् प्राणपदं तत्र। उत्क्रान्त्यभावे हि गत्यागत्योरप्यभावो विज्ञायते। पूर्वपक्षिणा उक्तं गत्यागत्योः श्रवणेन उत्क्रान्तिरपि
बुद्धेरेव इति ज्ञायते इति अत्र विपरीतमुच्यते इदानीम् उत्क्रान्तिः आत्मनो नास्ति इत्युच्यते चेत् गतिः आगतिः एतद्द्वयमपि आत्मनो नास्त्येव स्वयं नास्ति इति स्वरूपेण नास्ति बुद्धौ विद्यमानम् उत्क्रमणम् आरोप्य व्यवहर्तुं शक्यते इति अवगन्तव्यं न हि अनपसृप्तस्य देहात् गत्यागतिः स्यातां देहात् स्वरूपेण अनपसृप्तस्य आत्मनः गत्यागति स्याताम् इति न गत्यागति अपि न स्यातां स्वरूपेण तु नास्ति नस्तः एवम् उपाधिगुणसारत्वात् जीवस्य अणुत्वादिव्यपदेशः प्राज्ञवत् सूत्रं तद्गुणसारत्वात् तु तद्व्यपदेशः प्राज्ञवत् तद्गुणसारत्वात् तु तद्व्यपदेशः विभुत्वातिरिक्तपरिमाणवत्वव्यपदेशः प्राज्ञवत् इति दृष्टान्तः पश्यन्तु परमात्मनः अपि एवं परिच्छिन्नपरिमाणवत्वव्यपदेशः अस्ति सः कथं योजनीयः उपाधिमादाय खलु योजनीयः तद्वदेव इदमपि योजनीयम् इति यथा प्राज्ञस्य परमात्मनः प्राज्ञशब्दः अत्र परमात्मपरः प्राज्ञस्य परमात्मनः सगुणेषु उपासनेषु उपाधिगुणसारत्वात् अनीयस्त्वादिव्यपदेशः अनीयान् व्रीहेर्वा यवाद्वा मनोमयः प्राणशरीरः सर्वगन्धः सर्वरसः सत्यकामः सत्यसङ्कल्पः इत्येवं प्रकारः एतत् सर्वं कथं योजनीयम् इत्युक्ते उपाधिमादाय योजनीयं तर्हि परिमाणमपि तथैव योजनीयं परमात्मनः अपि तथैव जीवस्यापि तथैव अस्तु इति एतावन्मात्रं न उत्क्रान्त्यादिकमपि परमात्मनः श्रूयते कदाचित् परमात्मनः उत्क्रान्ति प्राज्ञेनात्मना अन्वारूढः उत्सर्जन्याति एवमेवायमात्मा मनोमयः प्राणशरीरः इत्यादिषु स्वाधिमादाय योज्यते वा नाम सर्वात्मत्वात् परमात्मनः तथा मनस्तादात्म्यमपि अस्ति इति योज्यते भोः सर्वात्मत्वात् यद् योजनं तद् उपाधिमादाय योजनमेव सर्वात्मत्वात् योजनमिति भवता उक्तं खलु सम्यक् सत्यम् इदमेव उपाधिमादाय योजनमिति उपाधिमादाय इत्युक्तौ मायामादाय अर्थो वा न यदात्मकत्वं तस्य उच्यते तदादाय तन्मयः इत्युच्यते एवं मनोमयः इत्युक्ते मनस्तादात्म्यं वर्तते तस्य आरोपितं तादात्म्यं तदादाय मनोमयः इति परमात्मा उच्यते इत्युक्ते इदमेव यथा मन्दिरेषु विग्रहपरिच्छिन्नः भगवान् इति उच्यते उपाधिमादाय खलु व्यपदेशः यस्मिन् उपाधौ सः आरोपितः तम् उपाधिमादाय सः अयमेव अत्रैव वर्तते इति उच्यते नाम मया एवं चिन्तितं नाम मनोमयत्वं वस्तुतः अन्तःकरणस्य तदादाय उच्यते चेदैव उपाधिमादाय उच्यते इति वक्तव्यम् मनोमयत्वम् अन्तःकरणस्य न कथं कोऽर्थः तथा नापेक्षते नाम जीवस्य अथवा मनोमयः जीवः न मनोमयत्वं जीवस्य लिङ्गमित्युक्तं तत्र जीवस्य उपस्थापकमित्युक्तम् एवं करणकरणिभावसम्बन्धः पुरस्फूर्तिकः इति तत् सत्यम् इति पूर्वपक्षिणा उक्तम् इति कृत्वा इदं जीवलिङ्गमित्युक्तं सिद्धान्तरीत्या तु यद्यपि तद् जीवलिङ्गमेव परन्तु अन्यथा नीयते एवं तत्र अन्यथा नीयते अन्यथा नयनकाले बहुव्रीहौ पूर्वपरामर्शकत्वं किञ्चित् वक्तव्यम् अतः प्रकृतमेव परामृश्यते प्रकृतमेव परामृश्यते प्रकृतश्च परमात्मा इति उपक्रमे श्रुतत्वात् इति न्यायेन तथा योजितं तावदेव तत्र योजनं तु उपाधिमादाय एव सोपाधिकत्वमादाय एव कः उपाधिः इत्युक्ते स एव उपाधिः अन्यः उपाधिः इति न येन उपाधिना व्यवह्रियते स एव उपाधिः अत एव मया मन्दिरस्थविग्रहदृष्टान्तः उक्तः येन विग्रहेण सह परिच्छिन्नः तमेव विग्रहमादाय परमात्मा अत्र अस्ति इति उच्यते एवम् इति उत्क्रान्तिरपि अत्र प्राज्ञेन आत्मना अन्वारूढः उत्सर्जन्याति इत्यस्ति इदम् तत्र किं भेदेन इति सूत्रमस्ति खलु सुषुप्त्युत्क्रान्त्योर्भेदेन इति अधिकरणं
सुषुप्त्युत्क्रान्त्योर्भेदेन इत्यत्र परमात्मा अत्र उत्सर्जन् याति इत्यत्र प्राज्ञेन आत्मना अन्वारूढः इत्यत्र प्राज्ञेन आत्मना प्राज्ञः आत्मा परमात्मा इति तत्र निर्णयः कृतः। तर्हि प्राज्ञेन आत्मना अन्वारूढः उत्सर्जन् याति इति प्राज्ञः परमात्मा एव इमम् अन्यत्र लोकान्तरं नयति प्राज्ञम् आत्मानम् आरुह्य अयं गच्छति इति वर्तते। इत्युक्ते परमात्मनः उत्क्रान्तिः श्रुता। इदं कथं योजनीयं? जीवेन सह परमात्मा अपि अस्मात् शरीरात् उत्क्रामति इति वचनं वर्तते। कथं योजनीयम् इति पृष्टे जीवस्य उत्क्रान्तिमादाय परमात्मनः उत्क्रान्तिर्योजनीया इत्येव। तर्हि परमात्मनः अपि उत्क्रान्तिः श्रूयमाणा यथा समर्थ्यते तावन्मात्रेण परमात्मनः अणुत्वमस्तु इति भवता न उच्यते। तद्वदेव जीवस्यापि समर्थ्यताम् इति उपाधिमादाय समर्थ्यताम्। विभुत्वमेव अस्तु, अणुत्वं मास्तु इति जातम्। इतः परं द्वितीयसूत्रस्य अवतारिका द्वितीयसूत्रं नाम सिद्धान्तसूत्रेषु द्वितीयसूत्रस्य अवतारिका स्यादेतत् यदि बुद्धिगुणसारत्वाद् आत्मनः संसारित्वं कल्प्येत ततः बुद्ध्यात्मनोर्भिन्नयोः संयोगावसानम् अवश्यं भावि इत्यतः बुद्धिवियोगे सति आत्मनः विभक्तस्य अनालक्ष्यत्वात् असत्वम् असंसारित्वं वा प्रसज्येत इति। कोऽयं प्रश्नः पश्यतु। यदि बुद्धिसम्बन्धात् आत्मनः संसारित्वम् इत्युच्येत तर्हि बुद्ध्यात्मनोः अत्यन्तभिन्नयोः संयोगावसानम् अवश्यं यः संयोगः तस्य संयोगस्य अन्त्यं भविष्यति कदाचित् संयोगः कदाचित् नष्टो भवेत् न भवति इति वक्तुं न शक्यते। यो यः संयोगः सः विनाशवान् इति व्याप्तिरस्ति इति कृत्वा यदा कदापि अयं संयोगो नष्टो भवेत् इति कृत्वा बुद्ध्या सह वियोगं प्राप्नुयात् आत्मा। यदा प्राप्नुयात् तर्हि तस्य अनालक्ष्यत्वात् असत्वं स्यात्। एका कोटिः तन्न युज्यते। असत्वं तु कथं वक्तुं शक्यते? एतावत्पर्यन्तं प्रतीयमानः खलु आसीत्, इदानीं न लक्ष्यते, न अभिव्यज्यते। अनालक्ष्यत्वम् अनभिव्यज्यमानत्वम्। इदानीं बुद्धिसम्बन्धो नास्ति इति कृत्वा यथा पश्यतु, घटादिषु आत्मसम्बन्धस्य सत्त्वेपि अनालक्ष्यत्वं कुतः? तत्र प्रतिबिम्बः न भवति इति कृत्वा प्रतिबिम्बन उपाधिर्नास्ति इति। तद्वदेव बुद्धिसम्बन्धः यदा आत्मनो नष्टो भवति तदा तस्य अनालक्ष्यत्वं स्यात् इति। अस्तु, अनालक्ष्यत्वमात्रेण असत्वं वक्तुं न शक्यते खलु इति चेत् सत्यम्। अतः द्वितीया कोटिः असंसारित्वं वा प्रसज्येत। असंसारित्वं स्यात्। यतः संसारस्तु बुद्धिसम्बन्धकृतः। बुद्धिसम्बन्धे विनष्टे संसारित्वं न स्यात् इत्युक्ते अस्य उत्तरं वक्तव्यं वा? अतः उत्तरं पठति इति। अस्य उत्तरं वक्तव्यं वा? सम्यगेव पूर्वपक्षिणा उक्तं। बुद्धिसम्बन्धे नष्टे आत्मनः संसारित्वं नष्टम् इति सम्यगेव, परन्तु पूर्वपक्षं सुषुप्तोऽपि नष्टं स्यात्। मध्ये मध्ये सुप्तिप्रलययोरपि यदा नाशो वक्तव्यः तदानीम् एवं स्यात् इति पृच्छति। तदा उच्यते एवं नास्ति, सुषुप्तौ वा प्रलये वा अत्यन्तवियोगो नास्ति। तात्कालिकवियोगः अयं। तात्कालिकवियोगोऽपि सर्वथा वियोगो न। बुद्धिवृत्तिर्न भवति इत्येव, सूक्ष्मरूपेण तिष्ठति। तर्हि कियत्पर्यन्तं तिष्ठति इत्युक्ते यावत्पर्यन्तं जीवस्य संसारित्वं तावत्पर्यन्तं तिष्ठति। तस्मात् ततः परं तु तस्य वियोगः इष्ट एव इति परिहर्तुम् अस्य प्रश्नस्य परिहारं वक्तुं सूत्रम्। आचार्यः, यो यः संयोगः सः विप्रयोगान्तः इति व्याप्तिः अभिमता वा? अवश्यं। नाम यो यः सादिस्संयोगः सः विप्रयोगान्तः इत्येव खलु वक्तव्यम्। अनादिसंयोगः कः अस्ति? अनादिसंयोगः नैयायिकानां नैयायिकरीत्या एवं नैयायिकरीत्या नास्ति। विभुद्वयसंयोगो नाङ्गीक्रियते। विभुद्वयसंयोगो मास्तु। नाम इदानीं विभुत्वमेव सर्वमूर्तसंयोगित्वमेव खलु विभुत्वं। मूर्तविभुतसंयोगः सः अनादिर्वा? अनादिर्न कथं भवति? मूर्तपदार्थाः सादे अनादयः न भवन्ति किल। यैः संयोगो वक्तव्यः
संयोगप्रतियोगिनां साधित्वे संयोगः कथं अनादिः? अस्माकं रीत्या इदानीं सत्कार्यवादः, तर्हि आकाशः अपि पूर्वमस्ति, तत् संयोगः अपि अस्ति इत्येव खलु? अस्माकं रीत्यापि अस्माकं तु अनादिसंयोगः वर्तते, परन्तु अनन्तसंयोगो नास्ति। तदेव मया पृच्छति। इदानीं योदुक्ता व्याप्तिर्नास्ति। यो यः संयोगः सः विप्रयोगान्तः इति तु व्याप्तिरस्ति एव, तस्याः व्याप्तेः भङ्गो नास्ति। अतः उत्तरं पठति। अत्र वस्तुगत्या अस्माभिः बुद्धिसंयोगः इति नोच्यते एव। संयोगः इति पूर्वपक्षिणा पृष्टं तावदेव। नैयायिक अभिमतसंयोगः अत्र नेष्यते। नैयायिकाभिमतसंयोगश्चेत् कथं भवति? अन्यत्र स्थितस्य अन्यत्र सम्बन्ध नाम पृथक् स्थितस्य पार्थक्येन स्थितस्य यः सम्बन्धः स एव संयोगः इति खलु। एवमेव अत्र तु आत्मानं विहाय अन्यत्र स्थिता बुद्धिः कदाचित् आत्मनि संयोगं प्राप्तवती एवं नास्त्येव। संसारदशायां यावत् संसारं बुद्धिसम्बन्धः अस्त्येव। संसारकाले बुद्धिसम्बन्धं विना कदापि स्थितिर्नास्ति। तदेव उच्यते यावदात्मभावित्वाच्च न दोषस्तद्दर्शनात् इति। यावदात्मभावित्वात् इति सूत्रे अस्ति आत्मा यावत्पर्यन्तं तावत्पर्यन्तं बुद्धिसम्बन्धः इति प्रतीयते सूत्रात्, परन्तु तथा अर्थो न वक्तव्यः। प्रकृतम् आलोच्य तदनुसारेण अर्थो वक्तव्यः। न इयम् अनन्तरनिर्दिष्टदोषप्राप्तिराशङ्कनीया। कस्मात्? यावदात्मभावित्वात् बुद्धिसंयोगस्य। कथं व्याख्यानं करोति भाष्यकारः? यावदयम् आत्मा संसारी भवति, यावदयम् आत्मा भवति इति न, संसारी भवति। संसारित्वविशिष्टरूपेण यावत्पर्यन्तमयं तिष्ठति तावत् अस्य सम्यक् दर्शनेन संसारित्वं न निवर्तते। यावत् अस्य बुद्ध्या संयोगो न तावत् अस्य बुद्ध्या संयोगो न शाम्यति इति। तत्र सम्यक् दर्शनं विना अयं संयोगो न निवर्तते। बुद्धिसंयोगः आत्मनि कुतो न निवर्तते इति पृष्टे अयं वस्तुगत्या संयोग एव न, किन्तु आरोपिततादात्म्यम् इति वक्तव्यम्। आरोपिततादात्म्यम् आत्मनः अन्तःकरणेन कः सम्बन्धः इति पृष्टे आरोपिततादात्म्यम् इति वक्तव्यम्। इदञ्च तादात्म्यम् आरोपितमित्यनेनैव मिथ्याज्ञानकृतं नाम अज्ञानकृतम् इति ज्ञायते। अत एव तत्त्वज्ञानं विना न निवर्तते। तत्त्वज्ञानं विना न निवर्तते इति कृत्वा तत्त्वज्ञानपर्यन्तम् इदं तिष्ठति इति उपपादयितुं शक्यते। अतः यथा कथञ्चित् निवर्तेत इति तु न भवति। यावानेव अयं बुद्धि उपाधिसम्बन्धः तावदेव जीवस्य जीवत्वं संसारित्वञ्च परमार्थस्तु न जीवो नाम बुद्ध्युपाधिसम्बन्धपरिकल्पितस्वरूपव्यतिरेकेण अस्ति। बुद्ध्युपाधिसम्बन्धपरिकल्पितस्वरूपं विहाय जीवो नाम किमपि अस्ति वा? नास्ति। न हि नित्यमुक्तस्वरूपात् सर्वज्ञादि ईश्वरात् अन्यश्चेतनो धातुः द्वितीयः वेदान्तार्थ निरूपणायाम् उपलभ्यते। वेदान्तवाक्यनिरूपणायाम् ईश्वरादन्यो जीवो नोपलभ्यते। नान्योदोस्ति द्रष्टा श्रोता मन्ता विज्ञाता नान्यतद अतोस्ति दृष्टृश्रोतृ मन्त्रविज्ञातृ तत्त्वमसि अहं ब्रह्मास्मि इत्यादि श्रुतिशतेभ्यः। कथं तर्हि अवगम्यते यावदात्मभावी बुद्धिसंयोगः इति? तद्दर्शनादित्याह। यावदात्मभावित्वाच्च न दोषस्तद्दर्शनात् इति सूत्रार्थं व्याख्याति। तथा हि शास्त्रं दर्शयति योऽयं विज्ञानमयः प्राणेषु हृद्यन्तर्ज्योतिः पुरुषः स समानः सन्नुभौ लोकौ अनुसञ्चरति ध्यायतीव लेलायतीव इत्यादि श्रुतिः इमं विषयं दर्शयति। तत्र विज्ञानमय इति बुद्धिमयः इत्येतत् उक्तं भवति। प्रदेशान्तरे विज्ञानमयो मनोमयः प्राणमयश्चक्षुर्मयः श्रोत्रमयः इति विज्ञानमयस्य मन आदिभिः सह पाठात् इति। विज्ञानमयः परमेश्वरो न। कुतः? अयं शब्दः अन्यत्र मनोमय इत्यादि शब्दैः सह पठितः।
तस्मिन् वाक्ये मनोमयः प्राणमयः चक्षुर्मयः श्रोत्रमयः इत्युक्ते जीवः खलु प्रतीयते तेन तत् सहचरितत्वात् विज्ञानमयशब्देनापि जीव एव ग्राह्यः इति निर्णयितुं शक्यते बुद्धिमयत्वं च तद्गुणसारत्वेन अभिप्रयते पूर्वोक्तरीत्या यथा लोके स्त्रीमयो देवदत्तः इति स्त्रीरागादिप्रधानः अभिधीयते तद्वत् जातं स समानः सन् उभौ लोकौ अनुसञ्चरति इति लोकान्तरगमने अपि अवियोगं बुद्ध्या दर्शयति केन समानः तयैव बुद्ध्या इति गम्यते सन्निधानात् समानः सन् उभौ लोकौ अनुसञ्चरति इति लोकान्तरगमने अपि अवियोगं बुद्ध्याः दर्शयति बुद्ध्या सह वियोगो नास्ति इति दर्शयति केन समानः इत्युक्ते तयैव बुद्ध्या समानः यया बुद्ध्या या बुद्धिः लोकान्तरं सञ्चरति लोकान्तरं गच्छति तत् समानः सन् जीवोऽपि लोकान्तरं गच्छति समान इति कोऽर्थः तद्गुणसारः इत्येव तत् समानत्वं नाम तद्गुणसारत्वमेव अन्यत् किमपि नास्ति तदीयधर्माणाम् अध्यासेन स्वकीयत्वसम्पादनं कृतं येन सः गच्छति सन्निधानात् स एव तयैव बुद्ध्या इति गम्यते सन्निधानात् तस्याः एव सन्निहितत्वात् इह तच्च दर्शयति ध्यायतीव लेलायतीव इति एतदुक्तं भवति नायं स्वतो ध्यायति नापि चलति ध्यायन्त्यां बुद्धौ ध्यायतीव चलन्त्यां बुद्धौ चलतीव इति अपि च मिथ्याज्ञानपुरस्सरोऽयम् आत्मनः बुद्ध्यादिसम्बन्धः न च मिथ्याज्ञानस्य सम्यक्ज्ञानाद् अन्यत्र निवृत्तिरस्ति सम्यक्ज्ञानं विना निवृत्तिर्नास्ति इत्यतः यावत् ब्रह्मात्मतानवबोधः तावत् अयं बुद्ध्युपाधिसम्बन्धो न शाम्यति दर्शयति च वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते अयनाय किं दर्शयति तत्त्वज्ञानं विना उपायान्तरं नास्ति इति दर्शयति ननु सुषुप्तप्रलययोः न शक्यते बुद्धिसम्बन्धः आत्मनः अभ्युपगन्तुं सदा सौम्यतेन तदा सम्पन्नो भवति स्वमपीतो भवति इति वचनात् इति वचनविरोधात् सुषुप्त्यादिकाले सुषुप्त्यादिकाले मनसः सम्बन्धः बुद्धिसम्बन्धः अस्ति इति वक्तुं न शक्यते श्रुतिविरोधो भवति खलु इत्युक्ते तत् कथं यावदात्मभावित्वं बुद्धिसम्बन्धस्य इति अत्रोच्यते पुंस्त्वादिवत्वस्य सतोऽभिव्यक्तियोगात् अस्य अवतारिकारूपेण इदमुक्तं कृत्स्नविकारप्रलयाभ्युपगमाच्च कृत्स्नविकारस्य प्रलयः उक्तः सुषुप्तौ प्रलयकाले च तदानीं बुद्धिसम्बन्धो वर्तते इति कथं वक्तुं शक्यते इति शङ्कायां तत्र उच्यते पुंस्त्वादिवत्वस्य सतोऽभिव्यक्तियोगात् इति यथा लोके पुंस्त्वादीनि बीजात्मना विद्यमानान्येव बाल्यादिषु अनुपलभ्यमानानि अविद्यमानवदभिप्रयमाणानि यौवनादिषु आविर्भवन्ति इति पुंस्त्वं बाल्ये अनभिव्यक्तं यौवने अभिव्यक्तं भवति तर्हि बाल्ये नास्ति इत्यर्थो न सूक्ष्मरूपेण वर्तते न अविद्यमानानि उत्पद्यन्ते षण्डादीनामपि तदुत्पत्तिप्रसङ्गात् षण्डादीनां तु स्वतः एव पुंस्त्वं नास्ति इति कृत्वा नोत्पद्यते अन्येषां यौवने उत्पद्यते इति न अभिव्यज्यते एवम् अयमपि बुद्धिसम्बन्धः शक्त्यात्मना विद्यमान एव सुषुप्तप्रलययोः पुनः प्रबोधप्रभवयोः आविर्भवति एवं हि एतद् युज्यते आविर्भावमात्रम् इति न तु अत्यन्तविलयः एवं हि एतद् युज्यते न हि आत्यन्तिकी कस्यचित् उत्पत्तिः सम्भवति अतिप्रसङ्गात् यतः सत्कार्यवादः स्वीकृतः अस्माभिः आकस्मिकी इत्यस्ति नहि आकस्मिकी कस्यचित् उत्पत्तिः न एवं वा कस्यां पङ्क्तौ एवं हि एतद् युज्यते न हि आकस्मिकी कस्यचित् उत्पत्तिः सत्यं पङ्क्तिः मया न पठिता न हि आकस्मिकी कस्यचित् उत्पत्तिः सम्भवति अतिप्रसङ्गात् सत्कार्यवादः खलु अस्माकं सिद्धान्तः अतः आकस्मिकी उत्पत्तिः केनापि न वक्तव्या
परन्तु तस्य उपपत्त्यर्थं सत्कार्यवादाश्रयणं कर्तव्यम् इति च अस्माभिरुक्तं। दर्शयति च सुषुप्तौ उत्थानं सुषुप्तादुत्थानम् अविद्यात्मकबीजसद्भावकारितम् अविद्यात्मकं बीजं वर्तते सुषुप्तौ इति कृत्वा एव सुषुप्तेः सकाशात् उत्थानं सम्भवति, अन्यथा उत्थानमेव न स्यात्। सति सम्पद्य न विदुः सति सम्पद्यामः इति तैः व्याघ्रो वा सिंहो वा मशको वा इत्यादिकम् इत्यादिनात् इत्युक्ते तत्र सूक्ष्मरूपेण भवति इति तात्पर्यं ज्ञायते। तस्मात् सिद्धमेतत् यावदात्मभावी बुद्ध्याद्युपाधिसम्बन्ध इति। इतोपि निमेषद्वयेन एकं सूत्रं पठित्वा समापयितुं शक्यते। नित्योपलब्ध्यनुपलब्धिप्रसङ्गोऽन्यतरनियमो वा अन्यथा सूत्रं। तच्च आत्मनः उपाधिभूतमन्तःकरणं मनः बुद्धिः विज्ञानं चित्तम् इति च अनेकथा तत्र तत्र अभिलप्यते। क्वचिच्च वृत्तिविभागेन संशयादिवृत्तिकं मनः इत्युच्यते, निश्चयादिवृत्तिर्बुद्धिरिति इति ज्ञायते। सर्वं ज्ञायते। तच्च एवं भूतमन्तःकरणम् अवश्यम् अस्तीत्यभ्युपगन्तव्यम् इति। एवञ्च इदं सूत्रम् अन्तःकरणसत्त्वे किं मानम् इत्यपेक्षायां तदर्थमुक्तम्। अन्तःकरणसम्बन्धकृतं सर्वम् उपपादनीयम् इति भवता उच्यते। अन्तःकरणं नाम किञ्चित् अस्ति इत्यत्र किं मानं वर्तते इत्यपेक्षायां तदर्थं सूत्रं नित्योपलब्ध्यनुपलब्धिप्रसङ्गः अन्यतरनियमो वा अन्यथा इति। अन्यथा सूत्रार्थव्याख्यानम्। अन्यथा यदि बुद्धिः नाङ्गीक्रियेत इत्युक्ते अन्तःकरणं नाङ्गीक्रियेत तर्हि अन्यथा हि अनभ्युपगम्यमाने तस्मिन् नित्योपलब्ध्यनुपलब्धिप्रसङ्गः स्यात् इति। इत्युक्ते नित्योपलब्धिर्वा स्यात् सर्वथा अनुपलब्धिर्वा स्यात्। नित्योपलब्धिप्रसङ्गः अथवा सर्वथा अनुपलब्धिप्रसङ्गः विषयाणां नित्योपलब्धिः स्यात्। ज्ञायते खलु। स्वप्रकाशस्य आत्मनः सर्वत्र सम्बन्धस्य सर्वदा सत्त्वात् सर्वम् उपलभ्येत इति कृत्वा प्रतिकर्मव्यवस्था एव निरूपयितुं न शक्येत। सर्वम् अन्तःकरणं तद्वृत्तिः यत् सर्वम् आदाय खलु परिभाषायां निरूप्यते। तादृशं निरूपणं नित्योपलब्धि स्यात् इति कथम् आपादयितुं शक्यते? नित्यम् अनुपलब्धिः स्यात् इति आपादयितुं शक्यते। यतोहि आवरणभङ्गो न भवति अन्तःकरणभावे। न तदेव प्रथमतः नित्योपलब्धिः स्यात् इति आपादनीयं। कथं तत्? स्वप्रकाशस्य सावृतमेव अज्ञानमस्ति, आत्मा अस्ति, सावृतः एव। तदुपरि कोटिः सा। प्रथमतः आपादनं किं कर्तव्यम् इत्युक्ते आत्मनः स्वप्रकाशत्वात् स्वप्रकाशस्य आत्मनः सर्वेण सह सम्बन्धात् सर्वम् उपलभ्येत इति। तद्वारणाय आवरणं कल्प्यते इति यदि उच्यते तदा सर्वदा अनुपलब्धिः स्यात्। तथा वा? नाम इदानीम् अन्तःकरणान्यथानुपपत्या नित्योपलब्धिः स्यात् इति वक्तुं न शक्यते खलु इति। शक्यते। अन्तःकरणम् इति नास्ति तर्हि आत्मा स्वप्रकाशः सर्वेण सम्बद्धो वर्तते। अन्तःकरणम् अस्ति चेदपि सम्बद्धः एव। तत्पश्चात् वक्तव्यं भोः। अन्तःकरणं नास्ति अस्यां दशायां स्वप्रकाशस्य आत्मनः सर्वत्र सम्बन्धो वर्तते खलु। अस्ति। अन्तःकरणम् आदाय व्यवस्था कर्तव्या इति न वक्तव्यम् इदानीम्। आत्मा स्वप्रकाशः सर्वत्र सम्बद्धः तावन्मात्रेण सर्वं प्रकाशयेत्। एवं कोटिः न वक्तव्या वा? नागच्छति मम अज्ञानं ततः परम् अज्ञानं पश्चात् कल्प्यताम्। अज्ञानकल्पनात् पूर्वदशा मया उच्यते। अज्ञान आवरण। अस्तु इदानीं तर्हि अन्तःकरणं स्वीकृतं, ततः परं किं क्रियते? किमपि न क्रियते। अन्तःकरणं स्वीकृतं चेत् वा अज्ञानं न कल्पितं चेदपि अन्तःकरणस्वीकारेण परिहर्तुं शक्यते। कथम् इति भवता एव वक्तव्यं। परिभाषायाम् उक्तं। नाम अन्तःकरणं स्वीकृतम्, आत्मापि अस्ति, तर्हि सर्वेण सह सम्बद्धः आत्मा न प्रकाशते वा? सर्वदा विषयोपलब्धं न स्यात्। तदेव भवता एव वक्तव्यं। तत्रैव उक्तम् अज्ञानावरणप्रकल्पनं विनापि सम्बन्धार्थावृत्तिः इति पक्षः वर्तते। तत्र अन्तःकरणमादाय व्यवस्था। अज्ञानावरणं नैव उक्तं। प्रथमपरिच्छेदे परिभाषायाम् अज्ञानावरणम् उक्तं वा? जातं तावदेव। अज्ञानावरणं नैव उक्तम्। अज्ञानावरणमिति शब्द एव नास्ति परिभाषायां प्रथमपरिच्छेदे प्रत्यक्षपरिच्छेदे नास्ति। अज्ञानावरणमादाय कल्पनमित्यन्यपक्षः आवृतः आवरणनिवृत्त्यर्थावृत्तिः इति पक्षः अन्यः।
आवरणनिवृत्त्यर्था वृत्तिः इति पक्षे एव सा रीतिः पक्षद्वये सा रीतिर्नास्ति अज्ञानावरणमिति अनालोच्यैव प्रतिकर्मव्यवस्था कृता तस्मात् बुद्धिसम्बन्धम् आदाय कल्पयितुं शक्यते व्यवस्था कल्पयितुं शक्यते बुद्धिसम्बन्धोऽपि यदि नास्ति तर्हि किमपि कर्तुं न शक्यते इत्येव एवं नित्योपलब्धिप्रसङ्गः अथवा अनुपलब्धिप्रसङ्गो वा स्यात् इति आत्मेन्द्रियविषयाणाम् उपलब्धिसाधनानां सन्निधाने सति नित्यमेव उपलब्धिप्रसज्येत इदमेव आत्मा इन्द्रियं विषयः एतेषां परस्परसम्बन्धो वर्तते सन्निधाने सति नित्यमेव उपलब्धिप्रसज्येत अथ सत्यपि हेतुसमाधाने फलाभावः ततो नित्यमेव अनुपलब्धिप्रसज्येत सत्यपि हेतुसमवधाने फलाभावः यदि आत्मसम्बन्धो वर्तते हेतुर्वर्तते प्रकाशस्य विषयप्रकाशस्य कृते यो हेतुरावश्यकः सः वर्तते तथापि विषयप्रकाशो न भवति इति उच्यते वा तर्हि कदापि न स्यात् इति सत्यपि हेतुसमवधाने फलं नास्ति इत्युच्यते चेत् कदापि न भवति ततः नित्यमेव अनुपलब्धिप्रसज्येत नैवं दृश्यते अथवा अन्यतरस्य आत्मनः इन्द्रियस्य वा शक्तिप्रतिबन्धः अभ्युपगन्तव्यः इति अन्यतरस्य आत्मनः इन्द्रियस्य वा शक्तिप्रतिबन्धः आत्मा वर्तते इन्द्रियं वर्तते परन्तु शक्तेः प्रतिबन्धो भवति कदाचित् प्रतिबन्धो भवति इति वक्तव्यं न च आत्मनः शक्तिप्रतिबन्धः सम्भवति अविक्रियत्वात् आत्मनः वस्तुप्रकाशनशक्तेः प्रतिबन्धो भवति इति वक्तुं न शक्यते अविक्रियत्वात् नापि इन्द्रियस्य न हि तस्य पूर्वोत्तरयोः क्षणयोः अप्रतिबद्धशक्तिकस्य सतः अकस्मात् शक्ति प्रतिबध्येत शक्ति प्रतिबध्यते इति वक्तुमपि केन प्रतिबध्यते इति वक्तव्यम् एतत् सर्वम् अनुक्त्वा शक्तिप्रतिबन्धो भवति न वक्तव्यम् आत्मनः अपि शक्तिप्रतिबन्धो न भवति तस्मात् किं कर्तव्यम् इत्युक्ते बुद्धिसम्बन्धम् आदाय चेत् व्यवस्था कर्तुं शक्यते यद्यपि आत्मनः तत्र सर्वेण विषयेण सह सम्बन्धो वर्तते परन्तु वस्तुप्रकाशनाय अपेक्षितसम्बन्धो नास्ति इति एका कल्पना क्रियते अभिव्यङ्ग्यभावसम्बन्धो नास्ति सः सम्बन्धः कथं भवति इत्युक्ते बुद्ध्युपाधिकृत एव इति वक्तव्यम् इदानीं प्रतिकर्मव्यवस्था सिद्ध्यति अथवा प्रथमपरिच्छेदोक्तरीत्या आत्मा परिच्छिन्नो वर्तते इति कृत्वा विषयदेशे नास्त्येव सः इति कल्पनीयम् इदमपि कथं कल्पनं सम्भवति इत्युक्ते बुद्धिपरिच्छेदमादाय एव कल्पनीयं तस्मात् अन्तःकरणमिति पदार्थो नाङ्गीक्रियते इदं किमपि कल्पयितुं न शक्यते इत्येव न हि तस्य पूर्वोत्तरयोः क्षणयोः अप्रतिबद्धशक्तिकस्य सतः अकस्मात् शक्तिप्रतिबध्येत अकस्मादेवं शक्तिप्रतिबन्धो जायते इति वक्तुं न शक्यते तस्मात् तस्य अवधान अनवधानाभ्याम् उपलब्ध्यनुपलब्धी भवतः तत् मनः तस्मात् यस्य अवधान अनवधानाभ्याम् उपलब्ध्यनुपलब्धी भवतः तत् मनः इति सः पदार्थः उच्यते यस्य अवधाने सति उपलब्धिः यस्य अनवधाने सति अनुपलब्धिः तर्हि मनोव्यापारः इति किञ्चित् मध्ये कल्पनीयं तदादाय इयं सर्वापि व्यवस्था अस्माभिः निरूपयितुं शक्यते यथा साम्प्रदायिकैः निरूप्यते तथा अस्माभिः आलोचयितुं शक्यते तथा च श्रुतिः अन्यत्र मना अभूवं नादृशम् अन्यत्र मना अभूवं नाश्रौषम् इति अहम् अन्यत्र मनः अभूवम् अन्यत्र मनः यस्य सः तादृशः अभूवम् अतः न अदर्शं चक्षुर्व्यापारे सत्यपि विषयज्ञानं न जातम् इत्येवं लोकानुभवं दर्शयति श्रुतिः मनसा ह्येव पश्यति मनसा शृणोति इति मनस्सत्त्वं ग्राहयति श्रुतिः केवलम् अनुमानेन कल्प्यते इत्येव न श्रुतिरेव उपपत्तिमुक्त्वा दर्शयति मनस्सत्त्वं दर्शयति कामादयश्च अस्य वृत्तयः इति दर्शयति एतत् मनः इति किञ्चित् अस्ति इति उक्त्वा श्रुतिः न तूष्णीं भवति किन्तु सर्वोपि अयं विकारः आत्मनो न किन्तु अन्तःकरणस्य एव इत्यपि प्रदर्शयति कामसङ्कल्पः विचिकित्सा इति मन एव इति तस्मात् युक्तमेतत् तद्गुणसारत्वात् तद्व्यपदेशः इति युक्तं नाम कामसङ्कल्पादीनां यथा आत्मनि प्रतीतिः उपपादनीया येन न्यायेन उपपादनीया तेनैव न्यायेन परिमाणविषयेपि वक्तव्यं परिमाणमपि तथैव परिच्छिन्नं परिमाणं प्रतीयते तर्हि
परिमाणप्रतीतिरपि परिच्छिन्नपरिमाणप्रतीतिरपि तथैव वक्तव्या। तर्हि स्वाभाविकं यत् परिमाणं बुद्ध्यात्युपाधिं विहाय यत् परिमाणं तच्च विभुपरिमाणमेव इति अङ्गीकर्तव्यम् इति अधिकरणं समाप्तम्। अस्तु।